प्रयत्नं दद्विष्णाद्य परमं वदकं सदा वस्यन्ते सूरयाः दिवीव चक्षुराजदद्भिप्रासो विपन्यभोजाग्रवाकं तस्समिन्दते विष्णाद्य परमं वदकं पर्याप्त्यानन्तराजाय सर्वस्तोमोदिरात्तमोत्तमभवद्भवति सर्वस्याप्ते सर्वस्तदीप्ते सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय कल्याणनिधये नदयेतिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी समिद्धमालोकसुप्रं विप्रामसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसान्मोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तरङ्गाय विकिरानगरीपते वाग्यानां प्रयत्नं दद्विष्णाद्य परमं वदकं सदा वस्यन्ते सूरयाः दिवीव चक्षुराजदद्भिप्रासो विपन्यभोजाग्रवाकं तस्समिन्दते विष्णाद्य परमं वदकं पर्याप्त्यानन्तराजाय सर्वस्तोमोदिरात्तमोत्तमभवद्भवति सर्वस्याप्ते सर्वस्तदीप्ते सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय कल्याणनिधये नदयेतिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी समिद्धमालोकसुप्रं विप्रामसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसान्मोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तरङ्गाय विकिरानगरीपते वाग्यानां प्रयत्नं दद्विष्णाद्य परमं वदकं सदा वस्यन्ते सूरयाः दिवीव चक्षुराजदद्भिप्रासो विपन्यभोजाग्रवाकं तस्समिन्दते विष्णाद्य परमं वदकं पर्याप्त्यानन्तराजाय सर्वस्तोमोदिरात्तमोत्तमभवद्भवति सर्वस्याप्ते सर्वस्तदीप्ते सर्वमेव जयनाप्नोति सर्वं जयते श्रियकान्ताय कल्याणनिधये नदयेतिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् लक्ष्मी समिद्धमालोकसुप्रं विप्रामसच्युषे सच्युषे सर्वलोकानां वेङ्कटेशाय मङ्गलम् वेदवेदान्तवेद्याय मेघश्यामलमूर्तये पुंसान्मोहनरूपाय पुण्यश्लोकाय मङ्गलम् विश्वामित्रान्तरङ्गाय विकिरानगरीपते वाग्यानां प्रयत्नं दद्विष्णाद्य परमं वदकं सदा वस्यन्ते सूरयाः दिवीव चक्षुराजदद्भिप्रासो विपन्यभोजाग्रवाकं तस्समिन्दते विष्णाद्य परमं वदकं पर्याप्त्यानन्तराजाय सर्वस्तोमोदिरात्तमोत्तमभवद्भवति सर्वस्याप्ते सर्वस्तदीप्ते सर्वमेव